श्रीमद्भागवतम् 9வது स्कन्दं 10வது अध्यायम् अथ 10मोऽध्यायः श्रीशुक उवाच कट्वाङ्गाद्दीर्घबाहुश्च रघुस्तस्मात् पृथुश्रवाः अजस्ततो महाराजस्तस्मात् दशरथोऽभवत् तस्यापि भगवानेश साक्षात् ब्रह्ममयो हरिः अंशांशेन चतुर्धाघात् पुत्रत्वं प्रार्थितः सुरैः रामलक्ष्मणभरतशत्रुघ्ना इति संज्ञया तस्यानुचरितं राजन् ऋषिभिस्तत्त्वदर्शिभिः श्रुतं हि वर्णितं भूरि त्वया सीतापतेर्मुहुः गुर्वर्थे त्यक्तराज्यो व्यचरधनुवनं पद्मपद्भ्यां प्रियायाः पाणिस्पर्शाक्षमाभ्यां रुजितपथरुजो यो हरीन्द्रानुचाप्याम् वैरूप्याचूर्पणक्याः प्रियविरहरुषारोपितभ्रूविजृम्भ त्रस्ताब्धिर्बद्धसेतुकलदवदहनः कोसलेन्द्रोऽवतान्नः विश्वामित्राध्वरे येन मारीचाद्यान्निशाचराः पश्यतो लक्ष्मणस्यैव हता नैऋतपुङ्गवाः यो लोकवीरसमितो धनुरैः समुग्रं सीता स्वयंवरगृहे त्रिशतोपनीतम् आदाय बालकजलील इवेक्ष यष्टिं सञ्जीकृतं नृपविकृष्य भभेञ्जमध्ये जित्वानुरूपगुणशीलवयोङ्गरूपां सीताभिधां श्रियमुरस्याभिलब्धमानां मार्गे व्रजन् भृगुपतेर्व्यनयत् भ्रुरूढं दर्पं महिमकृदयस्त्रिरराजबीजां यसत्यपाशपरिवीतपितुर्निदेशं स्त्रैणस्य चापि शिरसा जगृहे सभार्यः राज्यं श्रियं प्रणयिनः सुहृदो निवासं त्यक्त्वा ययो वनमसूनिवमुक्तसङ्गः राक्षससूर्व्यकृतरूपमशुद्धबुद्धेस् तस्या करत्रिशिरदूषणमुख्यबन्धून् जघ्ने 14,000 कोदण्डपाणिरडमान उवास कृच्छ्रम् सीताकथाश्रवणदीपितहृच्छयेन सृष्टं विलोक्य नृपते दशकन्धरेण जघ्ने अद्भुतनवपुषाश्रममतोपकृष्टो मारीचमाशु विशिकेन यथा कमुग्रह रक्षोधमेन वृकवद्विभिनेशमक्षं वैदेहराजदुहितर्यपयापितायां भ्रात्रावणे कृपणवत्प्रियया वियुक्तः श्रीसङ्गिनां गतिमिति प्रत्ययं शचार धक्त्वा आत्मकृत्य हतकृत्य महत्कबन्धं सख्यं विधाय कपिभिर्दयिता गतिं तैः भूत्वाथ भालिनि हते प्लवकेन्द्रसैन्यैर्वेलामकात्स मनुजो जपवार्चिताङ्घ्रिः यद्रोषभिभ्रमविवृद्धकटाक्षपाद सम्प्रान्तनग्रमकरो भयकीर्णघोषः सिन्धुशिरस्यर्हणं परिगृह्य रूपी पादारविन्दम् उपगम्य बभाषयेतत् न त्वां वयं जडधियो नो विधाम भूमन् कूटस्थमादिपुरुषं जगतामधीशम् यत्सत्त्वतः सुरगणा रजसः प्रजेशा मन्योषभूतः पतयः स भवान् गुणेशः कामं प्रयाहि जहि विश्रवसोऽमेहं
त्रैलोक्य रावणमवाप्नुहि वीरपत्नीम् बुध्नीः सेतुमिह ते यशसो वितत्ये गायन्ते दिग्विजयिनो यमुपेत्य भूपाः बध्वो ददो रघुपतिर्विविधात्रिकूटैः सेतुं कपीन्द्रकरकम्पितभूरुहाङ्गैः सुग्रीवनीलहनुमत्प्रमुखैरनिकैर्लङ्कां विभीषणदृशा आविशदग्रदत्ताम् सा वानरेन्द्रबलरुद्धविहारकोष्ठ श्रीद्वारगोपुरसधोवलभीविटङ्का निर्भज्यामानिदिशनध्वज हेकुम्ब शृङ्गाडका गजकुलैर्हृदिनीव घूर्णा रक्षपतिस्तदवलोक्य निकुम्भकुम्भ धूम्राक्षधुर्मुखसुरान्दनरान्दगादीन् पुत्रं प्रहस्तमधिकाय विगम्बनादीन् सार्वाणगान् समहिनो ददकुम्भकर्णम् तां यातु धानपृतनाम शिशूलशाप प्राशरष्टिशक्तिशरतोमरखड्गदुर्गाम् सुग्रीवलक्ष्मणमरुत्सुतगन्धमाद नीलाङ्कतर्क्षपणसादिभिरन्वितोघात् तेनीकपारघुपतेरभिपत्य सर्वे द्वन्द्वं वरुतमिभ पत्तिरथास्वयोधैः जघ्नुद्रुमैर्गिरिगदेषु बिरङ्गदात्याः सीता भीमर्षहतमङ्गल रावणेशान् रक्षपतिस्वबलनष्टिमवेश्य निरुष्ट आरुह्य यानकमथाभिससार रामम् स्वस्यन्दने द्युमतिमातलिनोपनीते विभ्राजमानमगनन्निशितैक्षुरप्रैः रामस्तमाह पुरुषादपुरीशयन्नः कान्ताशमक्षमसतापकृताश्ववत्ते त्यक्तत्रपस्य फलमद्य जुगुप्सितस्य यच्छामि काल इव कर्तुरलङ्घ्य वीर्यः एवं क्षिपधनुषि सन्धितमुत्ससर्ज बाणं स वज्रमिव तद्रुद्वयं बिभेद सोऽसृग्भमन् दशमुखैर्न्यपतद्विमानाद् दाहेति जल्पति जने सुकृतीव रिक्तः ततो निष्क्रम्य लङ्काया यातु धान्यः सहस्रशः बन्धोदर्या समं तस्मिन् प्ररुदत्य उपाद्रवन् स्वान् स्वान् बन्धून् परिष्वच्य लक्ष्मणेषुभिरर्धितान् रुरुदु सुस्वरं दीनाग्नन्त्य आत्मानमात्मना हा हतास्म वयं नाथ लोकरावण रावण कं यायाच्छरणं लङ्का त्वद्विहीना परार्धिता नैवं वेद महाभाग भवान् कामवशं गतः तेजोनुभावं सीताया येन नीतो दशामि मां कृतैषा विधवा लङ्का वयं च कुलनन्दन देहकृतोऽन्नं कृत्रा न मात्मा नरकहेतवे। श्रीशुक उवाच स्वानां विभीषणशक्रे कोसलेन्द्रानुमोदितः पितृमेधविधानेन यदुक्तं साम्बरायिकं ततो ददर्श भगवान् अशोकवनिकाश्रमे क्षामां स्वविरहव्याधिं शिंशपामूलमास्थिताम् रामप्रियतमां भार्यां दीनां वीक्ष्यान्वकम्पत आत्मसन्दर्शनाह्लाद विकसन्मुखपङ्कजाम् आरोप्यारुरुहे यानं भ्रोतृभ्यां हनुमद्युतः
विभीषणाय भगवान् दत्त्वा रक्षो घनौषधाम् सङ्कामयुष्य कल्पान्तं ययोचीर्णव्रतः पुरीम् अवकीर्यमानः कुसुमैर्लोकपालार्पितैः उपगीयमानाचरितशतधृध्यादिभिर्मुधा गोमूद्रायावकं श्रुत्वा भ्रातरं वल्कलाम्बरं महाकारुणिकोऽथभ्यजटिलं स्तण्डिलेशयं भरतप्राप्तमाकर्ण्य पौरमात्य उपरोहितैः पादुके शिरसि न्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्रश्भिरात् गीतवादित्रनिस्वनैः ब्रह्मघोषेण च मुहुः पठत्रिभिर्ब्रह्मवादिभिः स्वर्णकक्षपतागभिर्है मैषित्रध्वजैरथैः सदश्वैरुक्मसन्नाहैर्भटैः पुरटवर्मभिः श्रेणिभिर्वारमुख्याभिर्भृत्यैश्चैव पदानुगैः पारमेष्टान्युपादाय पाण्यान्योच्छावचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्न हृदये क्षणः पादुके न्यस्य पुरदः प्राञ्जलिर्बाष्पलोचनः तमश्लेष्य चिरं दोर्भ्यां स्नापयन्नेत्रजैर्जलैः रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येर्हसत्तमाः तेभ्यः स्वयं नमः शक्रे प्रजाभिश्च नमस्कृतः धुन्वन्त उत्तरसाङ्गात् पतिं वीक्ष्य चिरागतम् उत्तराः कोसलां माल्यैः किरन्तो ननृतुर्मुदा पादुके भरदो गृह्णाच चामरव्यजनोत्तमे विभीषण स सुग्रीव श्वेतच्छत्रं मरुत्सुतः धनुर्निषङ्गान् शत्रुघ्न सीतातीर्थकमण्डलुम् अबिभ्रद्दङ्गदः खड्गं हैमं चर्मक्षरान् नृप पुष्पकस्तोन्वितस्त्रीभिः स्तूयमानस्य वन्दिभिः विरेज भगवान् राजन् ग्रहैश्चन्द्र इवोदितः भ्रातृभिरनन्दितः सोऽपि सोत्सवं प्राविशत्पुरीं प्रवेश्य राजभवनं गुरुपत्नी स्वमातरं गुरून् वयस्या वरजान् पूजितः प्रत्यपूजयन् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणांस्तन्व इवोतिताः आरोप्याङ्केऽभिषिञ्चन्त्यो बाष्पौघैर्विजहूसुषः जदा निर्मुच्य विधिवत् कुलवृद्धैः समं गुरुः अव्यषिञ्चत् यथैवेन्द्रं चतुसिन्धुजलादिभिः एवं कृतशिरस्नानः सुवासास्रव्यलङ्कृतः स्वलङ्कृते सुवासोभिर्भ्रातृभिर्भार्यया बभौ अग्रहेदाशनं भ्रात्रा प्रणिपत्य प्रसादितः प्रजा स्वधर्मनिरता वर्णाश्रमगुणान्विताः जुगोपपितृवत् रामो मेनिरे पितरं च तं त्रेतायां वर्तमानायां कालकृतसमोऽभवत् रामे राजनिधर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुघा आसन् प्रजानां भरतर्षभ नादिव्याधिजराग्लानि दुःखशोकभयक्लमाः मृत्युशानि क्षतां नासीद् रामे राजन् यथोक्षजे
एकपत्नीव्रतधरो राजर्षिचरितशुचिः स्वधर्मं गृहमेधीयं शिक्षयन् स्वयमाचरत् प्रेम्णानुवृत्तया शीलेन प्रश्रयावनता सती धिया ह्रिया च भावन्या भर्तुः सीता हरन्मनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।